ओम प्रणव पठामः। ओम तत्र अस्तु आदौ मङ्गलम् मुनित्रयं नमस्कृत्य स्तुतिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। गतपाठे अस्माभिः कृत्यतुल्याख्या अजात्या इति ततश्च वर्णो वर्णेन इति ततः कडाराः कर्मधारये इति ततः कुमारश्रमणादिभिः इति च सूत्रं पठितम्। इति सूत्रचतुष्टयं गतपाठे पठितम्। अधुना अग्रिमं सूत्रं पठिष्यामः। चतुष्पादो गर्भिण्या चतुष्पादो गर्भिण्या इति सूत्रे द्वे पदे स्तः। चतुष्पादः इति एकम्, गर्भिण्या इति च द्वितीयम्। चतुष्पादः इति चतुष्पाद इति शब्दस्य प्रथमविभक्तेः बहुवचनं भवति। तत्रैव गर्भिण्या इति गर्भिणी इति ईकारान्तस्य तृतीयाविभक्तेः एकवचनं भवति। तत्र कथं विग्रहः इति चेत् चत्वारः पादाः यासान् ताः चतुष्पादः इति स्त्रीलिङ्गे विगृह्यते। बहुव्रीहिः भवति। प्रथमान्तं पदम् अस्ति खलु, प्रथमाविभक्तेः बहुवचनम् अत्र अस्ति। ततः तदेव समानाधिकरणेन तत्पुरुषः विभाषा इत्यादि अनुवर्तनं भवत्येव। प्रकृते सूत्रार्थः उच्यते चतुष्पाद जातिवाचिनः गर्भिणी शब्देन सह प्राग्वत् इति। नाम चतुष्पाद जातिवाचिनः सन्ति ये शब्दाः, ते शब्दाः नाम तादृशजातिवाचकः शब्दः यः चतुष्पादं बोधयति। नाम पशवः, पशुविशेषाः अत्र पूर्वपदत्वेन गृह्यन्ते। जातिवाचिनः गर्भिणी शब्देन, गर्भिणी यः शब्दः तेन सह प्राग्वत् नाम तत्पुरुषसमासो भवति इत्यर्थः। एवञ्च उदाहरणं तु तत्र गोगर्भिणी इति निर्मीयते। गौश्चासौ गर्भिणी च इति विग्रहः तत्र भवति। अतः गोगर्भिणी इति भवति। तत्र विशेष्यस्य पूर्वनिपातार्थमिदं सूत्रं भवति। कीदृशी गौः इति चेत् गर्भिणी गौः। गर्भिणी यदि तु विशेषणसमासः उच्येत तर्हि गर्भिणी इत्यस्य शब्दस्य पूर्वनिपातः स्यात्। तत्तु नापेक्षितम्। गो इति विशेष्यरूपस्य एव पूर्वनिपातः भवतु, एतदर्थम् इदं सूत्रम् अस्ति। सूत्रार्थे चतुष्पाद जातिवाचिनः इति उच्यते। कुतः जातिवाचिनः इति अर्थः आगतः? अनुवृत्त्या तु न लभ्यते। अथवा प्रकृते कथं सः अर्थः उच्यते इति चेत् कथयति व्याख्याता। किं जातिग्रहणं कर्तव्यम् इति वार्तिकम् अभिप्रेत्य आह चतुष्पाद जातिरिति। नाम अत्रैव वार्तिकं पठितं खलु, चतुष्पाद जातिरिति वक्तव्यम् इति। अतः गर्भिणी चासौ गौश्च इति विग्रहे निर्मीयते। तदेव व्याख्यात्रापि उक्तं विशेष्यस्य पूर्वनिपातार्थम् इदं सूत्रम्। कथयति जातिरिति किं कालाक्षी गर्भिणी इति।
नाम जातिवाचकं यदि न क्रियेत तर्हि जातिवाचकभिन्नं यत् पदं वर्तते तस्य पदस्यापि गर्भिणी इति शब्देन सह समासः भविष्यति। यथा कालाक्षी इति अस्ति। कालम् अक्षिः, कालम् अक्षि यस्याः सा कालाक्षी। कालशब्दः वर्णपर्यायोऽपि अस्ति खलु। कालः समयपर्यायस्तु अस्ति एव, समयपर्यायः एव, वर्णपर्यायोऽपि अस्ति इति भाति। जानपदकुण्डकोणस्थलभाजनागकाल तत्र पठितम् काली काला इति तत्र वर्ण इति अर्थेन सह सम्बन्धः आसीत्। काल इत्यस्य ततः कृष्णवर्णविशेषः। तर्हि प्रकृते तु जातित्वं नास्ति। कालाक्षी इति शब्दः स्वयमेव विशेषणरूपः वर्तते, जातित्वं न भजते। जातित्वं तु यस्यां वर्तते सा अस्ति गौः। अतः जातित्वाभावे समासः न भवति। कालाक्षी गर्भिणी अनयोः समासो न भवति इति प्रत्युदाहरणं व्याख्यात्रा दत्तम्। मूले अपि प्रत्युदाहरणं दत्तम् अस्ति। नेह स्वस्तिमति गर्भिणी। स्वस्तिमति, स्वस्ति नाम कल्याणं, कल्याणपरकम् आशीर्वादवचनम्। स्वस्तिमति, स्वस्ति अस्याः अस्ति अथवा अस्याम् अस्ति, तादृशी स्वस्तिमती एषा का गर्भिणी। प्रकृते स्वस्तिमती इति जातिवाचकः शब्दः नास्ति, अतः कृत्वा समासः अपि न भवति। स्वस्तिमती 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 गर्भिणी इति न वक्तव्यम्, स्वस्तिमती गर्भिणी इति वक्तव्यम्। अतः प्रकृते समासाभावः। स्वस्तिमती गर्भिणी इति जाति नाम इति प्रत्युदाहरणं जातिवाचक नाम जातिग्रहणं कृतं तद्विषयस्य वा अथवा चतुष्पादो गर्भिण्या इत्यस्य वा इत्यपि चिन्तनीयम्। स्वस्तिमती काचिदस्ति, सा महिला अस्ति, परन्तु सा तु चतुष्पाद न भवति। परन्तु स्वस्तिमती चेत् स्वस्तिमती तु गौः अपि भवितुमर्हति खलु। एवं स्वस्तिमती तु गौः अपि भवितुमर्हति। अतः उभयत्रापि प्रत्युदाहरणं भवितुमर्हति वा इति भाति। एकवारं व्याख्यान्तरं पश्यामि। स्वस्तिमती गर्भिणी कल्याणयुक्तया स्वस्तिमती नामक गर्भिणी। ओहो, एतेन संज्ञा शब्दः गृहीतः इति वा? सत्यं, संज्ञा शब्दः एव गृहीतः अस्ति एकेन व्याख्यात्रा। यहाँ पर स्वस्तिमती शब्द के जातिवाचक न होने के कारण समास नहीं हुआ। स्वस्तिमती यह गाय का नाम है। ओहो, क्वचित इतिहासे प्रसंगे स्वस्तिमती इति काचित् गौः अस्ति, तस्य यथा नन्दिनी इति रघुवंशे तद्वत् स्वस्तिमती इति अपि स्यात्। अतः संज्ञात्वात् प्रकृते समासो न भवति इति। एकक्षणं फुट्नोट् ददामि। स्वस्तिमती संज्ञा एषा संज्ञा क्व व्यवहृता, कः ऐतिहासिकः प्रसङ्गः तत् द्रष्टव्यम्। एवं किल। एवञ्च महिषगर्भिणी, महिषी चासौ गर्भिणी च महिषगर्भिणी, अजा चासौ गर्भिणी च अजगर्भिणी, सर्वत्र पुंवद्भावः भविष्यति। गौश्चासौ गर्भिणी च इत्यत्रापि पुंवद्भावः भवति, परन्तु भेदः न दृश्यते। यतः गोशब्दः पुल्लिङ्गे अपि अस्ति, स्त्रीलिङ्गे अपि अस्ति। महिषी चासौ गर्भिणी च तत्र समाससमये पुंवद्भावोऽपि भवति। पुंवत्कर्मधारय जातीय देशीयेषु इति। अपि च
अजगर्भिणी इत्यत्रापि, मृगगर्भिणी इत्यत्रापि वक्तुं शक्यते। अस्तु, एतावान् विषयः अस्मिन् सूत्रे वर्तते। समीचीनम्। ओम स्पष्टम्। अग्रे गच्छामः। आमाम्। अग्रे सूत्रमस्ति, द्वितीयाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रम्, मयूरव्यंसकादयश्च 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 इति। मयूरव्यंसकादयः प्रथमाविभक्तेः बहुवचनं, च इति अव्ययम्। मयूरव्यंसकः आदौ येषां ते, मयूरव्यंसकादयः बहुव्रीहिः भवति। तत्र कथयति, एते निपात्यन्ते, सूत्रार्थकरणसमये कथयति। मयूरव्यंसकादिगणे ये शब्दाः पठिताः ते निपात्यन्ते, नाम यथा ते समस्तशब्दाः श्रूयन्ते लोके अथवा व्यवहारे, ते यथावत् स्वीकृत्य आचारेण अत्र पठिताः। कुतः? यतः तत्र समासविधाने क्लेशः अस्ति, अथवा समासविधानं पार्थक्येन येषां नोक्तम् आचार्येण, अथवा समासं वक्तुम् अत्र कश्चन क्लेशः भवति, अथवा सूत्रैः एते शब्दाः न सिद्ध्यन्ति इति कारणात् मयूरव्यंसकादयः गणः एकः कृतः। तत्र विशिष्टाः केचन प्रयोगाः आचार्येण दृष्ट्वा अत्र उपनिवेशिताः। अस्तु, वयं मयूरव्यंसकादिगणे पठितानां शब्दानां व्यवस्थाविषये इदानीं ज्ञास्यामः। ततः पूर्वं मयूरव्यंसकादिगणस्य एकवारं पाठः आवश्यकः। तत्र के शब्दाः, कीदृशाः शब्दाः वर्तन्ते इति परिचयः एकवारं भवतु। अतः एकवारं गणपाठं पठामि। तत्र एवं शब्दाः भवन्ति: मयूरव्यंसक, छात्रव्यंसक, कम्बोजमुण्ड, यवनमुण्ड छन्दसि, हस्ते गृह्य, हस्तगृह्य, पादे गृह्य, पादगृह्य, लाङ्गुले गृह्य, लाङ्गुलगृह्य, पुनर्दाय। गणसूत्रमेकमस्ति। एहीडादयोऽन्यपदार्थे, एहीडं वर्तते, एहि यवं वर्तते, एहि वाणिजा क्रिया, अपेहि वाणिजा, प्रेहि वाणिजा, एहि स्वागता, अपेहि स्वागता, एहि द्वितीया, अपेहि द्वितीया, प्रेहि द्वितीया, एहि कटा, अपेहि कटा, प्रेहि कटा, आहर कटा, प्रेहि कर्दमा, प्रोह कर्दमा, विधमचूड़ा, उद्धमचूड़ा, उद्धरचूड़ा, आहर चेला, आहर वसना, आहर सेना, आहर वनिता, आहर विनता। द्विविधः एषः शब्दः। आहर वनिता, आहर विनता। कृन्त विचक्षणा, उद्धरोत्सृजा, उद्धरावसृजा, उद्धम विधमा, उत्पच निपचा, उत्पत निपता, उच्चावचम, उच्च नीचम, आचोपचम, आचपराचम, नखप्रचम, निश्चप्रचम, अकिंचन, स्नात्वा कालक, पीत्वा स्थिरक, भुक्त्वा सुहित, पोष्यपापीयान्, उत्पत्त्यशाकला, निपत्यरोहिणी, निषण्णश्याम, अपेहि प्रघसा, एहि विघसा, इह पञ्चमी, इह द्वितीया। तदनन्तरं पुनः एकं गणसूत्रम् अस्ति। इदं द्वितीयं गणसूत्रं भवति। जहि कर्मणा बहुलमाभीक्ष्ण्ये इति।
तस्य एव अंशः भवति। कर्तारं च विदधाति। तदनन्तरं जहिजोडः, जहिजोडं, जहिस्तम्भं, जहिस्तम्भः, उज्जहिस्तम्भं। पुनः तृतीयं गणसूत्रम् अस्ति मयूरव्यंसकादिगणसूत्रम्। आख्यातमाख्यातेन क्रिया सातत्ये। तस्य उदाहरणानि अश्नीत पिबत, पचत भृज्यत, खादत मोदत, खादत वमत, खादता चमत, आहर निवप, आहर निष्किरा, आवप निष्किरा, उत्पच विपच, भिंदी लवण, कृन्धि विचक्षण, पच लवण, पच प्रकूट, आकृतिगणोऽयम्। नाम एषः आकृतिगणः अस्ति। इतोपि अन्यान् प्रयोगान् वयं दृष्ट्वा ये शिष्टप्रयोगाः सन्ति, परन्तु सूत्रैः न सिद्ध्यमानानि सन्ति, न सिद्ध्यन्ति, तेषाम् अपि अत्र अन्तर्भावः भवितुम् अर्हति। आकृतिगणः अस्ति, अतः तेन एते अपि प्रयोगाः सिद्ध्यन्ति। के? अकुतो भयः, कान्दिशीकः, कान्देशीकः, आहो पुरुष, आहो पुरुषिका, अहमहमिका, यदृच्छा, एहिरेयाहिरा, उन्मृजावमृजा, द्रव्यान्तरम्, अवश्यकार्यम् इति मयूरव्यंसकादयः। एते शब्दाः मयूरव्यंसकादिगणे पठिताः। अस्तु, गणपाठः अस्माभिः कृतः। इदानीं गणपाठे विद्यमानानां केषाञ्चन शब्दानां ग्रन्थकारेण प्रकृते व्यवस्था उच्यमाना वर्तते। नाम किमर्थम् अस्य गणस्य गणपाठस्य अपेक्षा इति कथयति। उदाहरणे प्रविशति। किं? मयूरव्यंसक इति। व्यंसकश्चासौ मयूरश्च इति विग्रहः। मूले तु उक्तं मयूरो व्यंसकः, मयूरव्यंसकः। विग्रहः एवमुच्यते। व्यंसकशब्दस्य अर्थः कथ्यते मूलेव। व्यंसको धूर्तः। नाम व्यंसकः धूर्तः भवति। अस्मिन् विषये कथयति एषः। अत्र कोशो मृग्यः। नाम अस्मिन् विषये कोशः द्रष्टव्यः। कस्मिन् कोशे धूर्तार्थः उक्तः इति द्रष्टव्यम् इति। मृग्यः नाम अन्वेषणीयः कोशः इति। शब्दकल्पद्रुमादौ तु अस्ति, वाच एतद् अमरकोशादिषु अपि अस्ति वा इति एकवारं द्रष्टव्यम् इति कथयति एषः। कदाचित् अन्वेष्टुं गतवान् स्यात्, न लब्धं स्यात्। चतुरः इत्यपि अर्थः भवति। कस्य? व्यंसकः इत्यस्य। धूर्तः इति तु अत्र ग्रन्थकारेण उक्तः। काकः व्यंसकः न भवति खलु। काकस्य विशेषणं भवितुम् अर्हति। इति कथयति। गुणवचनत्वात् व्यंसकशब्दस्य पूर्वनिपाते प्राप्ते इदं वचनम्। एवं खलु। पूर्वनिपातः भवति स्म गुणवचनत्वात्। गुणवचनत्वात् तद् विशेषणत्वं भजते स्म। एवं खलु। पूर्णगुणसुहितार्थसदव्ययतव्यसमानाधिकरणेन। न तत्र तु भिन्नः विषयः। अस्तु गुणशब्दः तत्रापि पठितः। एवमेव। नाम गुणशब्दत्वात् तस्य पूर्वनिपातः प्राप्तः। तथा चेत् व्यंसकमयूरः इति स्यात्, परन्तु अपेक्षितं किं? मयूरव्यंसकः इति अपेक्षितम्। अतः विशेष्यरूपस्य मयूर इत्यस्य एव पूर्वनिपातः भवतु। एतदर्थं मयूरव्यंसक इति शब्दस्य अत्र पाठः कृतः। गणपाठे सविधेव अस्ति द्वितीयः शब्दः। अत्र न उदाहृतः, अत्र एक एव उदाहृतः। छात्रव्यंसकः। छात्रापि धूर्ताः भवन्ति खलु केचन, सर्वे न। अतः तेषां कृतेपि पाणिनिना एकः शब्दः लिखितः अस्ति। अस्तु, इदानीं विशिष्टान् शब्दान् आदाय कथयन् अस्ति, तत्र व्यवस्थां कथयन् अस्ति। अन्यत्रापि
एषा व्यवस्था ज्ञातुं शक्या। किं कथयति? प्रयोगं साधयति। उच्चावचं तस्य विग्रहः मूले उक्तः। उदक्च अवाक्च उच्चावचं मूले अग्रिमा पङ्क्तिः का अस्ति? उदक्चावाक्चोच्चावचं तस्य कथं तद् विगृह्य कथं पठनीयम्? उदक्च वाक्च नाम उदक् च वाक् च अनयोः समासं कृत्वा नाम उदक् वाक् अनयोः समासं कृत्वा उच्चावचम् इति भवति इत्यर्थः। पठितः आसीत् खलु एषः शब्दः गणे। अग्रे कथयति उदक् शब्दस्य उच्च इति आदेशः। व्याख्याता कथयति नाम प्रकृते उदक् इति यः शब्दः वर्तते तस्य स्थाने उच्च इति आदेशः भवति। गणे पाठसामर्थ्यात् निपातनसामर्थ्यात् इत्यर्थः। अवाक् शब्दस्य अवचादेशः भवति अवच इति। अतः उदक शब्दस्य तु उच्च इति आदेशः कृतः। उच्च अवच मेलनेन उच्चावच सुअम् उच्चावचम् इति प्रयोगः सिद्ध्यति। एवं खलु? उच्चावचनैकभेदम् इत्यमरः। अनेकभेदाः येषां भवन्ति यस्य भवन्ति। हिन्द्यामपि वदामः खलु वयम् उबड् खाबड् इति। यत्र नैकभेदम् अनेकभेदयुक्तम् इत्यर्थः। एवमेव अयमपि शब्दः पठितः आसीत् अस्माभिः गणपाठे निश्चप्रचम् इति। निश्चितञ्च प्रचितञ्च निश्चप्रचम् इति। निश्चितशब्दस्य निश्चादेशः प्रकृते, प्रचितशब्दस्य च प्रचादेशः निपातनवशात्। शब्दद्वयस्य समासः अस्ति अत्र निश्चितं प्रचितम् इति। निश्चित प्रचित एतत् शब्दद्वयेन समासः क्रियते, परन्तु यदा समासः भवति तदा निश्चित इत्यस्य स्थाने निश्च इति आदेशः, प्रचित इत्यस्य स्थाने प्रच इति आदेशः। निश्चप्रचम् नाम निश्चयेन इत्यर्थः। निश्चितार्थः एव तत्र, परन्तु समासः समासगतव्यवस्था च काचिदपि नोक्ता इति कृत्वा निपातनमेव साक्षात् कृतम्। एवं किल? नास्ति किञ्चनेति अकिञ्चन इति शब्दः अपि श्रुतः स्यात् गणपाठसमये। नास्ति किञ्चन यस्य सः अकिञ्चनः भवति। अतः अकिञ्चन शब्दः अपि अत्र निपातितः वर्तते मयूरव्यंसकादिगणे। कथयति व्याख्याता चन इति अव्ययम् अप्यर्थे। अपि इत्यस्मिन् अर्थे चन इति अव्ययम् भवति। चित् इत्यपि चन इत्यपि तत्र अपि अपेः च अर्थाः सन्ति बहवः। अपेः के अर्थाः इति कोशः द्रष्टव्यः। अस्तु, नास्ति किमपि यस्य इत्यर्थे बहुव्रीह्यपवादस्त्रिपदतत्पुरुषः इति। वस्तुतः विग्रहं श्रुत्वा वयम् इत्थं प्रतीतिं कुर्मः यदत्र बहुव्रीहिः स्यात्। नास्ति किमपि यस्य अन्यपदार्थ प्रधानत्वम् इव अनुभूयते, परन्तु प्रकृते तत्पुरुष एव अपेक्षितः। बहुव्रीह्यपवादभूतः त्रिपदतत्पुरुषः अपेक्षितः। त्रीणि पदानि कानि इति चेत् न किं चन एतत् पदत्रयमेलनेन अकिञ्चन इति सिद्ध्यति। त्रिपदतत्पुरुषः तु जायते एव। ततः अग्रिमं कार्यं किम् अस्ति इति चेत् नयो नकारस्य लोपश्च निपात्यते। नयः यः नकारः वर्तते नाम न इति यः पठितः तस्य नकारस्य लोपः अपि अत्र निपात्यते इत्यर्थः। न लोपो नयः इति तु नात्र प्रवर्तते।
कुतः नाम न किं चन इत्यवस्थायां न इत्यस्य नकारस्य निपातनम् एतेन सूत्रेण कुतः आपतितम्? किं न लोपोनयः इत्यनेन सूत्रेण अत्र नकारस्य लोपः वक्तुं न शक्यते वा? तत् कथयति नाम इति तु न अत्र प्रवर्तते, नाम न लोपोनयः इत्यस्य सूत्रस्य तु अत्र प्रवृत्तिः नास्ति। कुतः इति चेत् किं शब्दस्य उत्तरपदत्वाभावात् न लोपोनयः इति या व्यवस्था अस्ति सा व्यवस्था पठिता वर्तते अलुगुत्तरपदे इति अधिकारे षष्ठाध्यायस्य तृतीये पादे। ज्ञायते किल? नाम न लोपोनयः इति नयः लोपं तदैव करिष्यति यदा उत्तरपदं किमपि लप्स्यते। अतः प्रकृते नकारात् परे उत्तरपदं नास्ति। न किं चन इति त्रिषु पदेषु अपि उत्तरपदत्वं किं भजते? चन इत्यस्य उत्तरपदत्वम् अस्ति। कुतः कथयति? किं शब्दस्य उत्तरपदत्वाभावात् नाम प्रकृते न इति एतदनन्तरं यः किं शब्दः वर्तते सः उत्तरपदत्वं न भजते। कुतः? समासचर्मखण्डे एव उत्तरपदशब्दस्य रूढत्वात्। नाम उत्तरपदं समासे किं गृह्यते? यत् चरमखण्डत्वं भजते, नाम सर्वान्ते यद् भवति तद् उत्तरपदत्वं भवति। तर्हि प्रकृते उत्तरपदं किम् अस्ति? प्रकृते उत्तरपदं चन इति अस्ति। चन च नयः परे नास्ति। नयः परे तु किम् इति अस्ति। किम् इति च उत्तरपदत्वं न भजते। अतः न लोपो नयः इत्यस्य प्रकृते प्रवृत्तिः न भवति। अतः नयः नकारस्य लोपः अपि अत्र निपात्यते। अतः अकिञ्चनः इति त्रिपदतत्पुरुषः अत्र सिद्ध्यति। एवं खलु? अतः अकिञ्चनः इति प्रयोगः तत्र मयूरव्यंसकादिगणे पठितः। अत्र काश्चन व्यवस्थाः सूत्रैः न प्राप्यमाणाः आसन्, परन्तु ताः व्यवस्थाः अपेक्षिताः। गणे निपातनवशात् ताः व्यवस्थाः स्वयमेव सिद्ध्यन्ति इति निपातनम्। ज्ञायते? अग्रे उदाहरणम् अस्ति। किम्? नास्ति कुत इति मूले उक्तं। किम्? नास्ति कुतः भयं यस्य सः अकुतो भयः। तस्य अर्थं कथयति व्याख्याता। कुतोऽपि भयम् अस्य नास्तीति विग्रहस्य अर्थः, नाम अस्य विग्रहस्य अयम् अर्थः अस्ति। नाम अस्य न कुतश्चिदपि भयं वर्तते इत्यर्थः। अकुतो भय इति प्रयोगः अस्ति। अकुतो भयः बह्व्रीह्यपवादस्तत्पुरुषः। प्रकृते अपि तत्पुरुषः विधीयते। नकारस्य च नयः लोपः अपि निपात्यते। एवं खलु? कुतः इति अव्ययं वर्तते, न इति आरम्भे वर्तते। अतः प्रकृते अपि बहुव्रीहिं प्रबाध्य तत्पुरुष संज्ञार्थं प्रकृतगणे अकुतो भयः इति शब्दः सूत्रकारेण पठितः। स्पष्टम्? एकः प्रयोगः दृष्टः स्यात्, प्रयोगः श्रुतः स्यात् गणपाठसमये। सर्वान्ते मया पठितः आसीत् द्रव्यान्तरम्। तादृशम् एव प्रयोगम् अत्र वदन्नस्ति राजान्तरम् इति। वयं वदामः खलु यत् ग्रामान्तरं, राजान्तरम् अथवा बालकान्तरम्। एवं रीत्या तादृशाः प्रयोगाः कथं सिद्ध्यन्ति तत्रापि अनुवर्तयामः। तत्रापि प्रयोगसिद्ध्यर्थं सन्ति केचन क्लेशाः, नाम समासार्थं सन्ति केचन क्लेशाः, अथवा सूत्रैः तेषां राजान्तरं, बालकान्तरं, बालिकान्तरम् इत्यादि प्रयोगानां सिद्धिर्न जायते इति कृत्वा गणे निवेशः कर्तव्यः तादृशानां शब्दानाम् इत्यर्थः।
कुतो किम् उक्तम् अन्यः राजा राजान्तरम् मूले उक्तम् अन्यः राजा राजान्तरम् इति कथयति अग्रे व्याख्याता अत्र अन्तरशब्दः अन्यपर्यायः अन्तरशब्दः यः श्रूयते राजान्तरम् तत्र तस्य अन्यः इति पर्यायः अस्ति तस्य स्थाने अन्य शब्दः विग्रहवाक्ये ज्ञेयः इदं विग्रहवाक्यमस्ति किम् अन्यः राजा इति नित्यसमासत्वेन अस्वपदविग्रहौचित्यात् इति नित्यसमासः अत्र भवति राजान्तरम् इत्यादिषु नित्यसमासः भवति तर्हि नित्यसमासस्तु अस्वपदविग्रहः भवति इति अस्माभिः अव्ययीभावादिषु विस्तरेण पठितम् मध्ये मध्ये तादृशी चर्चा इतोपि कृता एव अतः विग्रहे अन्यः राजा इति इत्येव श्रूयते अन्तरः राजा इति न श्रूयते अन्तर इति शब्दस्य स्वतन्त्रः प्रयोगः एव नास्ति अस्मिन् अर्थे नाम अन्यार्थे अतः एव अन्यः राजा इति विग्रहः क्रियते नित्यसमासत्वञ्च राजान्तरम् इत्यस्य व्याख्यानादेव ज्ञेयम् नाम राजान्तरम् इत्यादिषु नित्यसमासः कथम् इति तत्तु व्याख्यानादेव ज्ञेयम् व्याख्यानञ्च किम् अत्र इति चेत् व्यस्तः प्रयोगः न श्रूयते अन्तरं बालकं पश्यामि अथवा अन्तरं चषकम् आनयतु इत्यादयः प्रयोगाः भवन्ति वा न खलु बालकान्तरं पश्यामि अथवा चषकान्तरम् आनय एवं रीत्या एव प्रयोगाः श्रूयन्ते नाम यत्र अन्तरशब्दः तत्र तत्र अन्ते प्रयुक्तः भवति तादृशाः एव प्रयोगाः अस्माभिः श्रूयन्ते एवं खलु अतः प्रयोगपरिपाटिं दृष्ट्वा व्याख्यानं कृत्वा अस्माभिः उच्यते अन्तरशब्दयुक्तानां नित्यसमासत्वं भवति इत्यर्थः अत्र अन्तरशब्दस्य परनिपातः अन्तरशब्दस्य च प्रकृते परनिपातः भवति इत्यपि अस्ति अतः एतादृशाः नाम बालकान्तरं नगरान्तरं देशान्तरम् एतादृशाः सर्वेपि प्रयोगाः मयूरव्यंसकादिगणनिपातनवशात् साधनीयाः किमिति भवतः शब्दः न श्रूयते किमिति सन्ध्यन्तरम् तेपि सर्वेपि ते प्रयोगाः तत्र एकस्मात् सन्धेः परसन्धिं यावत् भवितुमर्हति सन्ध्यन्तरं नाम तदेव सन्ध्यन्तरं नाम अपरः सन्धिः इत्यर्थः अपरः सन्धिः तत्तु वाक्यस्य प्रयोगः कथं क्रियते भवता इति तु तस्य उपरि अस्ति विषयः यथा ग्रामान्तरम् उच्यते तर्हि एकस्मात् ग्रामात् अपरग्रामं यावत् ग्रामान्तरम् इत्यस्य अर्थः एकस्मात् ग्रामात् अपरं ग्रामं यावत् इत्येव न ग्रामान्तरं नाम अन्यः ग्रामः तावदेव अन्यः ग्रामः एतावदेव भवान् प्रयोगं कथं करोति तथा अस्ति अहं ग्रामान्तरं गच्छामि अहम् अस्मात् ग्रामात् ग्रामान्तरं गच्छामि तत्तु वाक्येनैव ज्ञेयं परन्तु ग्रामान्तरम् इत्यस्य अयं नार्थः यत् एकस्मात् ग्रामात् अपरं ग्रामं यावत् इति तथा न अस्य तु अयमेव अर्थः अन्यः ग्रामः तावदेव एवमस्ति इति इदानीम् अग्रे उदाहरति चिन्मात्रम् इत्यस्ति परन्तु चिन्मात्रम् इति आकृतिगणत्वात् एतेन स्वीकृतम् इति भाति यतः गणपाठसमये चिन्मात्रम् इति शब्दः तु मया न दृष्टः गणपाठः यदा पठितः मया तदा चिन्मात्रम् इति शब्दः न दृष्टः गणपाठे अतः आकृतिगणत्वात् ग्रन्थकारेण सः शब्दः स्वीकृतः इति चिन्तयामि अस्तु किमर्थं सः शब्दः आकृतिगणत्वात् तत्र निवेशितः का तत्र आपत्तिः समासाय इति चेत् पठामः किं कथयति मात्रं कार्त्स्ने अवधारणे इत्यमरः कार्त्स्ने नाम सामग्र्ये समग्रतायाः भावे इत्यर्थः अवधारणे अवधारणार्थे अपि मात्रशब्दः प्रयुज्यते
एतावदमात्रम्। कुतः अत्र तस्य निवेशः इति चेत् नित्यसमासत्वसूचनाय अश्वपदविग्रहः इति। चिदेव इति अश्वपदविग्रहः क्रियते। चित् एव इति विग्रहः अस्ति। तत्र एव इत्यनेन निर्धारणार्थः गम्यते। क्व लौकिकविग्रहे। एतस्यापि नित्यतया समासः भवति। नाम मात्रम् इति पार्थक्येन प्रयोक्तुं न शक्यते, यथा हिन्द्यादौ उपयुज्यते। मात्र यह विषय हम जान लिए अथवा मात्र हमें भोजन ही चाहिए इति अन्यासु भाषासु मात्र इत्यस्य स्वतन्त्रं प्रयोगं कुर्मः खलु, तथा न। अतः तत्र अवधारणाद्यर्थे मात्र इति शब्दः यः वर्तते सः शब्दः तत्र नित्यतया समस्यते। अतः नित्यसमाससूचनाय एव अत्र अलौकिकविग्रहवाक्ये लौकिकविग्रहवाक्यं किं चित् एव इति यन्मूले उक्तम् खलु। अतः अश्वपदविग्रहः कथयति अग्रे निपातनात् अनुनासिकनित्यता इत्याहुः। इदानीं चित् मात्र अत्र यरोनुनासिकेनुनासिको वा इत्यनेन सूत्रेण विकल्पेन अनुनासिकत्वं भवति खलु। एतद् मुरारी एतन्मुरारी इति वत्। एवं चेत् चित् मात्रं चिद्मात्रं चिन्मात्रम् इति स्यात्, परन्तु नित्यतया एव अनुनासिकः अपेक्षितः, अनुनासिकाभावः नापेक्षितः। तच्च नित्यानुनासिकत्वं प्रकृते निपातनात् सिद्ध्यति इति आहुः इति केचन कथयन्ति इत्यर्थः। एवं किल। अतः चिन्मात्रम् इत्यादयः प्रयोगाः अपि अत्र गणे संस्थाप्य साधिताः सन्ति ग्रन्थकारेण। एवं खलु। अत्र मात्र इति शब्दः न प्रत्ययः, मात्रच् इति प्रत्ययोऽपि अस्ति खलु। तादृशप्रत्यये परतः तु नित्यतया तत्र अनुनासिकत्वं भवत्येव। तत्र यरोनुनासिकेनुनासिको वा इत्यत्र प्रत्यये भाषायां नित्यम् इति वार्तिकं पठितं, तेन नित्यतया तत्र भवति किम् अनुनासिकत्वं। परन्तु एतादृशव्याख्यानेन ज्ञायते यत् प्रकृते मात्र इति शब्दः वर्तते, न तु प्रत्ययः वर्तते। तत्र तु चिन्मयम् चिन्मात्रम् इत्यादिषु तु तत्र प्रत्ययः वर्तते मात्रच इति। प्रकृते मात्र इति प्रत्ययः न, प्रकृते तु शब्दविशेषः वर्तते। एवार्थे प्रयुक्तः कश्चन शब्दविशेषः एषः वर्तते। तस्य च तदेव प्रकारान्तरेणापि सिद्धिः भवितुमर्हति। मा धातोः त्रन् इति प्रत्ययं कृत्वा कार्त्स्न्यार्थे दृश्यते कोशेषु। एवं किल। अग्रे कः विचारः। आख्यातमिति गणसूत्रं मूले उक्तं किम्। आख्यातमाख्यातेन क्रियासातत्ये। सूत्रार्थः उच्यते क्रियासातत्ये गम्ये तिङन्तं तिङन्तेन समस्यते। गणसूत्रमस्ति इदं। सः तत्पुरुषः इत्यर्थः। एतावत्पर्यन्तम् अस्माभिः पठितं पूर्वं यत् सुबन्तं सुबन्तेन समस्यते, क्वचित् पर्यभूषयत् अनुव्यचलत् इत्यादिषु प्रयोगेषु तिङन्तं तिङन्तेन सुबन्तं तिङन्तेनापि समस्यते इत्यपि पठितं। तत्तु वेदे एव अव्ययं विभक्ति इत्यादि सूत्रसमये अस्माभिः पठितमासीत्। परन्तु क्वचित् तिङन्तं तिङन्तेन समस्यते। अतः तिङन्तं तिङन्तेन समस्यते तेन यानि उदाहरणानि कानिचन सिद्ध्यन्ति तेषाम् अत्र मयूरव्यंसकादिगणे पाठः
प्रयोगवशात् कर्तव्यः। आख्यातम् आख्यातं नाम तिङन्तम् इति। आख्यातम् आख्यातेन परन्तु क्रिया सातत्ये, सातत्यं नाम नैरन्तर्यम्, क्रियायाः सातत्ये गम्यमाने एव इति तत्रोदाह्रियते। किम्? अश्नीत पिबत इत्येवं सततं यत्र अभिधीयते सा अश्नीत पिबता। तत्र इह असुबन्तत्वेऽपि समासः अश्नीत पिबत। अश्धातोः तत्र लोटि मध्यमपुरुषे बहुवचने प्रयोगः भवति। अश्नीत एवं पिबत पाधातोः पापानेति धातोः लोटि मध्यमपुरुषे बहुवचने पिबत एवं खलु रूपं भवति। अतः क्रियापदत्वम् अस्ति उभयोः अपि। तर्हि प्रकृते अश्नीत इति तिङन्तस्य नाम आख्यातस्य पिबत इति आख्यातेन सह समासः भवति। उभयत्रापि असुबन्तत्वं वर्तते, तिङन्तत्वं वर्तते। नाम सुबन्तत्वं नास्ति, तिङन्तत्वम् अस्ति इत्यर्थः। तर्हि तिङन्तस्य तिङन्तेन समासः तु नोक्तः। वस्तुतः न च भवति, परन्तु क्वचिदेव भवति। यत्र यत्र भवति ते प्रयोगाः साक्षात् स्वीकृत्य अत्र स्थापिताः आचार्येण गणे। कथयति अग्रे क्रियारूपस्य अन्यपदार्थस्य प्राधान्यात् स्त्रीत्वात् इति। क्रियाद्वयमपि अस्ति अत्र। अश्नीत नाम खादत इत्यर्थः। अश्नाति, अश्नाति नाम खादति इत्यर्थः। तर्हि तत्र क्रियारूपस्य अन्यपदार्थस्य प्राधान्यात्, क्रियारूपस्य अन्यपदार्थत्वं भवति, अन्यपदार्थप्रधानत्वं भवति। अतः स्त्रीत्वात् टाप्, अतः प्रकृते स्त्रीत्वात् टाप् प्रत्ययः भवति। वस्तुतः टापे तु अन्यपदार्थप्रधानत्वं नापेक्षितम्। कुतः? यतः टाप् विधौ तत्र अनुपसर्जनात् इति अधिकारः आरभ्यते। अनुपसर्जनात् नाम प्रधानात् इत्यर्थः, उपसर्जनात् नाम गौणात् इति। अतः प्रकृते स्त्रीत्वात् टाप् अपि न प्राप्यमाणः आसीत्, सोऽपि गणे पाठसामर्थ्यात् प्राप्यते इति। अतः आदौ तु तिङन्तं यद् वर्तते अश्नीत, तस्य तिङन्तेन पिबत इत्यनेन सह समासः भवति। अश्नीत पिबत इति सिद्ध्यति। ततः प्रकृते टाप् अपि सूत्रे नाम गणपाठे एतस्य शब्दस्य निपातनवशात् सिद्ध्यति। अतः अश्नीत पिबत इति रूपं भवति। एवं खलु? एवं अग्रे कथ्यते एवं पचत भृज्यता इत्यादावपि। पचत भृज्यता इत्यादयः अपि प्रयोगाः सिद्ध्यन्ति इत्यर्थः। पचत इत्यपि प्रयोगः अस्ति एव खलु, इत्यपि क्रियापदत्वं भजते किल। एवञ्च भृज्यत, भृज्यत नाम भर्जनं कुरु इति। पचत नाम पाकं कुर्वन्तु, भृज्यत नाम तस्य पाकं कुरुत, अपि च भृज्यत नाम तस्य भर्जनं कुरुत इति। अतः तत्रापि समासः टाप् च गणे पाठसामर्थ्यात् ज्ञातव्यः। मूले उक्तं खलु पचत भृज्यत। एवमेव इत्यादावपि आदिशब्देन तत्र अन्यः अपि प्रयोगः दत्तः। खादत मोदत इत्यस्ति खलु। हरिः ओम्। खादतु मोदतु एवं किमिति किमिति भवतः शब्दः? खादतु मोदतु न खादत बहुवचनप्रयोगः अस्ति क्रियापदम्। तर्हि यूयं खादत तथैव स्यामः। यद् निपातनमस्ति मया चिन्तितं स्वस्य प्रयोगः भवितुमर्हन्ति।
नैव नैव खादत निपातनं तु समासस्य वर्तते भोः। समासस्यैव। निपातनविषयस्तु समासस्य वर्तते। तर्हि खादतु भवितुमर्हति, खादतु मोद। खादतु कुतः, खादत इति बहुवचने अस्ति खलु। आम्। खादतु इति एकवचनमादाय यदि कर्तुम् अपि समासः भवितुमर्हति वा इति चेत् तथा न। यथा भवान् वदेत् खादतु पिबतु, खादत पिबतुः, खादतु पिबतुः इति अपि प्रयोगः भवति वा इति चेत् न तथा। एते प्रयोगाः क्वाचित्काः एव, नाम शिष्टैः व्यवहृताः अथवा वाङ्मये श्रुताः प्रयोगाः क्वाचित्काः एव अत्र गणे निवेश्यन्ते। यस्य कस्यापि तिङन्तस्य येन केनापि तिङन्तेन सह समासं कृत्वा कथयितुं शक्नुमः इति नास्ति। खादत इति बहुवचनस्य तत्र प्रयोगः। मोदत इति तु न भवति। कुतः? तत्र मुद धातुः आत्मनेपदी। अतः खादत तस्य तु तत्र बहुवचने प्रयोगः भवति मोदध्वम्। खादत मोदध्वम् इति। तत्र गणे निपातनवशात् मोदध्वम् इत्यस्य मोदत इति जायते, टाप् इत्यादिकमपि आयाति। अतः खादत मोदत इति सिद्ध्यति। एवं खलु? नाम खादनं कुरुत अपि च मोदनमपि कुरुत, नाम आनन्देन खादन्तु तदनन्तरं सुखेन व्यवहरन्तु, सुखेन मोदम् अनुभवन्तु इति अर्थः। इति यत्र इति एतादृशवचनं यत्र कथ्यते, अतः सा खादत मोदता इति भवति इत्यर्थः। एवं किल? अतः आख्यातस्य आख्यातेन, आख्यातं यद्वर्तते तस्य आख्यातेन समासस्य इदम् उदाहरणम्। इमानि कानिचन उदाहरणानि समस्त पदानि यानि अत्र निपातनवशादेव सिद्ध्यन्ति, नास्ति अन्यः उपायः एतेषाम् उदाहरणानां साधनाय इत्यर्थः। तत्र गणसूत्रम् एकं पठितमासीत्, तस्य विषये कथयन्नस्ति किम्? एहीडादयोऽन्यपदार्थे इत्यस्ति। इदमपि गणसूत्रं व्याख्याता कथयति। अन्यपदार्थे एहीडादयः निपात्यन्ते इत्यर्थः। नाम एहीडादयः ये सन्ति शब्दाः ते अन्यपदार्थे निपात्यन्ते। उदाहरणं तत्र मूले दत्तं किम्? एहीड इति यस्मिन् कर्मणि तद् एहीडम् इति। तस्य विग्रहः कथं कृतः अधः पश्यतु व्याख्यायाम्। एहि ईडे इति विग्रहः। नाम एहि नाम आगच्छ, ईडे नाम स्तुतिं करोमि, स्तुतिं कुर्वे। ईडस्तुतौ उभयमपि क्रियापदमस्ति। एहि ईणगतौ इति धातोः लोटि मध्यमपुरुषे एकवचने, ईड ईड स्तुतौ इति धातोः लटि प्रथम उत्तमपुरुषस्य एकवचने। तदेव कथयति अग्रे किम्? ईडे इति लडुत्तमपुरुषैकवचनं, नाम लट्लकारस्य उत्तमपुरुषस्य एकवचनं भवति इत्यर्थः। एवं खलु? डकारात् एकारस्य नाम ईडे इत्यत्र डकारोत्तरवृत्तियः अस्ति, एकारः तस्य अकारादेशः सम्पद्यते इत्यर्थः। अतः एहीड, एहि ईड, एहि ईड अनयोः सवर्णदीर्घः भवति। एहीड सु अम्, एहीडम् इति प्रवर्तते। आगच्छतु स्तुतिं करोमि इति एतादृशं कर्म, इति एतादृशं यस्मिन् कर्मणि कथ्यते तत् कर्म किम्? एहीडम्। इदं कर्म एहीडम् अस्ति। अन्यपदार्थे इत्युक्तं खलु। अतः एहीडं किम्? किञ्चन कर्म। यत्र आगच्छतु स्तुतिं करोमि इति एतादृशं पूजादिकर्म अथवा राज्ञः स्तुत्यादिकर्म प्रवर्तते, तादृशं कर्म एहीडम् इति प्रयुज्य इति भवति इत्यर्थः।
अतः अत्रापि तिङन्तस्य तिङन्तेन समासः निपातनवशात् सिद्ध्यति इत्यर्थः। स्पष्टम्? आम्। एतादृशः एव अन्यः प्रयोगः दत्तः, एहि वयम् इति। तत्र एहि इति एकं क्रियापदं भवति, द्वितीयं क्रियापदं यौमि इति भवति। युमिश्रणामिश्रणयोः इति कश्चन धातुः, तस्य लट् लकारे उत्तमपुरुषस्य एकवचन यौमि इति प्रयोगः भवति, अथवा बहुवचनस्यापि स्वीकर्तुं शक्नुमः। यौमः इति प्रतिवेदने यौमि इति स्वीकृत एकवचनस्य स्वीकृतः प्रयोगः। अतः एहि अर्थात् आगच्छ, यौमि नाम मिश्रणं करोमि, बहुवचने चेत् मिश्रणं कुर्मः इति एतादृशं वचनं यस्मिन् कर्मणि प्रवर्तते तत्कर्म एहियवम् इति भवति। प्रकृते यौमि इति यत् क्रियापदम् अस्ति तस्य यव इति आदेशः भवति, अतः एहियवम् इति प्रयोगः सिद्ध्यति। अत्र एहियवम् प्रवर्तते कः अर्थः? नाम एवम् उदाहरणम् अवगन्तुं शक्यते। नाम यज्ञकर्म जायमानं वर्तते, तत्र यज्ञे आहुतिदानाय परस्परं केचन कथयन्तः सन्ति, अथवा कश्चन कञ्चन कथयन् अस्ति, एहि आगच्छ यौमः अथवा अहं यौमि, नाम मिश्रणं करोमि, तत्र विद्यमानानां पदार्थानां वा अथवा कस्यापि मिश्रणं करोमि इति एतादृशं वचनं यस्मिन् कर्मणि जायमानं वर्तते तत् कर्म एहियवं कर्म भवति। यतः अन्यपदार्थे एव उक्तम् अस्ति सूत्रे, एहीडादयः अन्यपदार्थे इति। एवं खलु? स्पष्टम्? अग्रे इतोपि एकं सूत्रम् अस्ति मूले पठितम्, तत्तु पश्चात् पठिष्यते, परन्तु ततः पूर्वं कश्चन विषयः मूले अस्ति, यः विषयः व्याख्यात्रा नोक्तः वर्तते। सूत्रं साक्षात् व्याख्याता इतः परम् अस्य सूत्रस्य आरम्भं कुर्वन् अस्ति। कस्य? जहि कर्मणा बहुलमाभीक्ष्णे कर्तारं चाविदधाति। परन्तु ततः पूर्वम् इतोपि काचित् पङ्क्तिः अस्ति मूले, सा द्रष्टव्या, सा न व्याख्याता अस्ति। किम्? उद्धर कोष्ठात् उत्सृज देहि इति यस्यां क्रियायां सोद्धरोत्सृजा। नाम अत्र विशेषः नास्ति, सामान्यः विषयः इति कृत्वा तत्र पङ्क्तेः अर्थः व्याख्यानं न कृतं केन व्याख्याता। नाम उद्धर, कोष्ठात् उत्सृज, नाम उद्धरं कोष्ठात् उत्सृज, कोष्ठात् निष्कासय इत्यर्थः, उद्धरं निष्कासय इत्यर्थः। अपि च देहि उद्धर नाम तस्य उद्धरणं कुरु, उत्सृज नाम उत्सृज नाम तद् तस्य उत्सर्जनं कुरु नाम देहि इति। देहि इति यस्यां क्रियायां प्रवर्तते सा क्रिया भवति उद्धरोत्सृजा इति। नाम उद्धरणम् अपि च उत्सर्जनम् इति द्वयं यस्यां क्रियायां प्रवर्तते सा उद्धरोत्सृजा क्रिया भवति इत्यर्थः। अत्रापि उद्धर उत्सृज अनयोः द्वयोः तिङन्तयोः समासानन्तरं तत्र टापा उद्धरोत्सृजा इति सिद्ध्यति। काचित् क्रिया अन्यपदार्थप्रधानत्वमेव अस्ति अत्रापि। अयमपि शब्दः एहीडादिगणे पठनीयः, एहीडादयः इति उक्तं खलु इत्यस्ति। एवञ्च अन्यः अपि प्रयोगः अस्ति, उद्धम विधमा इति। नाम उद्धम विधम इति यस्यां क्रियायां प्रवर्तते। उद्धम नाम श्वासं त्यजतु एतदर्थं, विधम नाम श्वासं स्वीकरोतु अन्तः। अतः एतादृशी प्रक्रिया यस्मिन् कर्मणि प्रवर्तते उद्धम इति आदेशपूर्वकं यस्मिन् अथवा इति
वचनपूर्वकं यत् कर्म प्रवर्तते तत् कर्म अथवा सा प्रक्रिया उद्धमविधमा भवति। योगकक्षा यत्र जायमाना भवति तत्र वक्तुं शक्यते। योगशिक्षकः वदति इदानीं भस्त्रिका प्राणायामे श्वासम् अन्तः स्वीकरोतु, इदानीं बहिः त्यजतु, उद्धम नाम पूरकं कुरु, विधम नाम रेचकं कुरु इति प्रक्रिया यस्मिन् इति एवं रीत्या यस्यां क्रियायां कथ्यते सा क्रिया उद्धमविधमा इत्यस्ति। अतः योग कक्षां दृष्ट्वा अथवा संध्योपासन समये कश्चन गुरुः स्वशिष्याय प्राणायामं पाठयन् भवति, तादृशीं च क्रियां दृष्ट्वा वयं कथयितुं शक्नुमः, पश्यतु अत्र उद्धमविधमा प्रवर्तमाना वर्तते। अतः विशिष्टाः एते प्रयोगाः सन्ति यत्र तिङन्तस्य तिङन्तेन समासः जायमानः अस्ति। कथयति असातत्यार्थमिह पाठः एहीडादिषु इत्यर्थः। नाम प्रकृते आख्यातम् आख्यातेन सिद्ध्यति क्रिया सातत्ये। तर्हि एतेषु किम् एहीड इत्यत्र वा उद्धरोत्सृज इत्यत्र वा उद्धमविधम इत्यत्र वा आख्यातम् आख्यातेनैव खलु अत्र समासं प्राप्तवान्। आख्यातः आख्यातेनैव समासः, आख्यातस्य आख्यातेनैव अत्र समासः अस्ति खलु। अतः पृथक्तया इदं गणसूत्रं कुतः इति चेत् कथयति असातत्यार्थम्। पूर्वं तु किमुक्तम् आख्यातम् आख्यातेन क्रियासातत्ये, नाम यत्र क्रियायाः नैरन्तर्यं भवति तत्रैव पचत भृज्यता खादत मोदता इत्यादिषु। प्रकृते तु क्रियासातत्यं नास्ति चेदपि समासः भवितुम् अर्हति। अत्र क्रियायाः नैरन्तर्यं न विवक्षितम्। अतः क्रियायाः असातत्यार्थे अपि केषाञ्चन तिङन्तानां तिङन्तैः सह समासः भवतु, तदर्थं ते शब्दाः सङ्कलय्य एहिडादिगणे पठिताः। अतः अस्य गणसूत्रस्य पाठः गणपाठकारेण कृतः इत्यर्थः। ज्ञायते? अग्रे गणसूत्रम् अस्ति। किम्? जहि कर्मणा बहुलमाभीक्ष्णे कर्तारं च विदधाति। एतत् सूत्रं वयं श्वः पठिष्यामः वा? अद्य अस्माकम् अस्मिन् ध्वनिकालांशे तस्य समाप्तिः न स्यात्, अथवा न भवितुमपि अर्हति। निमेषद्वयमस्ति खलु। अस्तु, तर्हि पठामः किञ्चित्। यदवशिष्यते तत् श्वः चर्चयिष्यामः, चिन्ता नास्ति। किमुक्तं पश्यतु, जहि कर्मणा बहुलम् इत्यपि गणसूत्रं, नाम इदमपि गणसूत्रमेव अस्ति। कर्ता अभिधीयते। अस्तु, श्वः एव पठिष्यामः एतत्। अन्तिमं गणसूत्रम् अस्ति, तत् श्वः एव पठिष्यामः। अद्य तावदत्रैव मङ्गलं कुरु। नित्यं नमस्कृत्य तृप्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। अस्तु, शुभदिनम्।